विरामः कर्तव्यो मध्याह्ने मुहूर्तकम् मलमूत्रोत्सर्जनार्थं तत्कथाकीर्तनान्नरैः वक्त्राक्षरं हि संकार्यं दिनादर्वाकृताप्तये कार्यं संक्षेपतो नित्यकर्म सर्वं प्रयत्नतः वक्तुः पार्श्वे सहायार्थम् अन्यस्थापस्तथाविदः पण्डितः संशयच्छेदा लोकबोधनतत्परः कथाविघ्नविनाशार्थं गणनाथं प्रपूजयेत् कथाधीशं शिवं भक्त्या पुस्तकं च विशेषतः कथां शिवपुराणस्य शृणुयादादरात् सुधीः श्रोतासु विधिना शुद्धः शुद्धचित्तः प्रसन्नधीः अनेककर्मविभ्रान्तः कामादिषड्विकारवान् स्त्रैणः पाखण्डवादी च वक्ता श्रोता न पुण्यभाग् लोकचिन्तां धनागार चिन्तां यदस्य च कथाचित्तः शुद्धमतिः स लभेत् पुण्यफलमुत्तमम् श्रद्धा भक्ति समायुक्तानान्यकार्येषु लालसाः वाक्यताश्चुद्धयोग्यग्राः श्रोतारः पुण्यभागिनः अवक्ता ये कथां पुण्यां शृण्वन्ति मां नराधमाः तेषां श्रवणं नास्ति फलं दुःखं भवे असम्पूज्य पुराणं ये यथाशक्त्या उपायनैः शृण्वन्ति मां कथां मूढात् स्युर्दरिद्रान् कथानां कथ्यमानायां गच्छन्त्यन्त्रत्रये नराः भोगान्तरे प्रणश्यन्ति तेषां तारादिसम्पदः सोष्णीश्वरमस्तकाये च शृण्वन्ति मां कथां नराः तत्पत्राश्च प्रयायन्ते पापिनः कुलदूषकाः ताम्बूलं भक्षयन्तो ये शृण्वन्ति मां कथां नराः स्वविष्णां खादयन्त्येतान् नरके यमकिङ्कराः ये च गङ्गासनारूढाः शृण्वन्ति मां कथां नराः भुक्त्वा ते नरकान् सर्वान् ततः काका भवन्ति ये वीराद्यासनारूढाः भवन् शृण्वन्ति मां कथां शवान् भुक्त्वा ते नरकान् सर्वान् वृक्षा भवन्ति वै प्रणम्य वक्तारं कथां शृण्वन्ति नराः भुक्त्वा ते नरकान् सर्वान् भवन्त्युर्जनपादपाः